श्रीमन्नारायणीयम् इरै मू दशकं चित्रकेतोपाख्यानं प्राचेतसस्तु भगवन्नपरोहि दक्षः त्वत्सेवनं यदि तर्गविवृद्धिकामः आविर्भभूविथ तदा लसदष्टबाहुः तस्मै वरं दधिततां च वधूमसिक्नीं तस्यात्मजास्त्वयुतमीश पुनस्तहस्रं श्रीनारदस्य वचसा तव मार्गमापुः नैकत्र वासमृषये स मुमोचशापं भक्तोत्तमस्तृशिरनुग्रहमेव मेने षष्ट्या ततो दुहिध्रुभिसृजतः कलौघान् दौहित्रसूनुरथ तस्य स विश्वरूपः त्वत्स्तोत्रवर्मितमजाप यन्द्रिद्रमाजौ देव त्वदीयमहिमा खलु सर्वजैत्रः प्राक्शूरसेन विषये किल चित्रकेतुः लब्ध्वैकपुत्रमत तत्र सपत्निसङ्घेरमुह्यदवशस्तवमाययासौ तं नारदस्तु सममङ्गिरसादयालुः सम्प्राप्य तावदुपदस्य सुतस्य जीवं कस्यास्मि पुत्र इति तस्य गिरा गिराविमोहम् त्यक्त्वा त्वदश्च न विधौ नृपतिं ययुङ्क्ता स्तोत्रञ्च मन्त्रमपि नारदतोथ लब्ध्वा तोषाय शेषवपुषो ननु ते तपस्यन् विद्याधराधिपतितां स हि सप्तरात्रे लब्ध्वाप्यकुण्ठमतिरन् वभजद्भवन्तम् भवन्तं तस्मै मृणालधवलेन सहस्रशीर्ष्णा रूपेण बद्धनुतिसिद्धगणावृतेन प्रादुर्भवन्न चिरतो नुतिभिः प्रसन्नो दत्त्वात्मतत्त्वमनुगृह्य तिरोदधाथ त्वद्भक् मौळिरथसोऽपि च लक्षलक्षं वर्षाणि हर्षुलमना भुवनेषु कामम् सङ्गापयन् गुणगणं तव सुन्दरीभिः सङ्गातिरेकरहितो ललितं च चार अत्यन्तसङ्गविलयाय भवत्प्रणुन्नो नूनं सरोप्य गिरिमाप्य महस्समाजे निःशङ्कमङ्ककृतवल्लभमङ्गजारिं तं शङ्करं परिहसन्नुमयाभिषेपे निःसम्भ्रमस्वयमयाचितशापमोक्षो वृत्रा त्वमुपगम्य सुरेन्द्रयोधी भक्त्यात्मतत्वखतनै समरे विचित्रं शत्रोरपि भ्रममपास्य गतपदं ते तत्सेवनेन दितिरिन्द्रवधोत्यतापि तन्प्रत्युतेन्द्रसुहृदो मरुतोऽभिलेभे భవన్ని దుష్టాయోదైవన్ తాదృశ్వమవమాం పవనాల చిత్రకేతుఖ్యానము అను ఇరువది మూడవ దశకం సమాప్తం షష్ఠస్కంధపరిచ్ఛేదం సమాప్తం नारायण नारायण गोविन्द श्रीमनारायण नारायण गोविन्द नारायण नारायण गोविन्द लक्ष्मी नारायण नारायण गोविन्द